अस्य श्रीरामरक्षास्तोत्रमहामन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवतानुष्टुप् छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। ध्यानं ध्यायेदाजानुबाहुं नुतशरदनुसम्बद्धपद्मासनस्थं पीतं वासोवसानं नवकमलदलस्पद्धिनेत्रं प्रसन्नं वामाङ्कारूढा सीतामुखकमलमिल्लल्लोचनं नीरदाभां नानालङ्कारदीप्तं ददतमुरुजटामण्डलं रामचन्द्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामकुटमण्डितं सासीतूनतनुर्भानपाणिं नक्तं क्षरान्तकं स्वलीलय जगत्रातुमाविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदां शिरो मे राघवः पातु फालं दशरथात्मजः कौशल्येयुदृशौ पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मकत्रातमुखौ सौमित्रिवत्सलः जिह्वं विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्निच्चित् मज्जं पातु करध्वंसिनाभिं जाम्भवदाश्रयः सुग्रीवेशः कटिं पातु शक्तिनी हन्मत्प्रभुः ऊरुरघुत्तमः पातु रक्षकुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्घे दशमकान्तकः पादौ विभीषणश्रीधः पातु रामोऽखिलं वपु। एतां रामबलोपेतां रक्षां यः सुकृति पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमचारिणच्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति। जगज्जत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारायेत्तस्य करस्तः सर्वसिद्धयः। वज्रपञ्चरनामेदं यो रामकवचं स्मरेत् आव्याहताग्न सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने राम रक्षां मे मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रीलोकानां रामः श्रीमान् सनः प्रभुः। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाञ्जिनाम्बरौ फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्तैतौ भ्रातारौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां रक्षकुलनिहन्तारौ त्रायेतां नो रघोत्तमौ। अत्तः सज्जधनुस्सावगविशुश्रूयुसावक्षयसुघनिसङ्गसंज्ञिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पदि सदैव गच्छताम्। सन्नद्धकवची खड्गिचापभानधरो युवा गच्छन्मनोरथन्नच्च रामः पातु स लक्ष्मणः। रामो दासरथिः शूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णः कौशल्येयो रघुत्तमः। वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमानप्रमेयपराक्रमण। इत्येतानि जपे नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः। रामं दूर्वाधलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिद्दिव्यन्न ते संसारिणोन्नरः। रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं नानाराक्षसवीरसूरनिधिनेधीरं महानायकं कौशल्यातनयं पवित्रचरितं वन्दे बुधश्यामलाम्। दैत्यानां नाशनाद्धञ्च करदुतदनुसंसिष्टरक्षाद्धपानिं योगिनां मानसेन्दुमुखकमलदया वीक्षणं भक्तबन्धुं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलां शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतयः पतये नमः। श्रीराम राम रघुनन्दन राम राम। श्रीराम राम भरताग्रज राम राम। श्रीराम राम रणकर्कश राम राम। श्रीराम राम शरणं भव राम राम। श्रीरामचन्द्रचरणौ मनसा स्मरामि। श्रीरामचन्द्रचरणौ वचसा गृह्णामि। श्रीरामचन्द्रचरणौ शिरसा नमामि। श्रीरामचन्द्रचरणौ शरणं प्रपद्ये। माता रामो मत्पिता रामचन्द्रः। स्वामी रामो मत्सखा रामचन्द्रः। सर्वस्वं मे रामचन्द्रो दयालुर्नान्यं जाने नैव जाने न जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा। पुरतो मारुतिरस्यन्तं वन्दे रघुनन्दनं। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। आपदामपहर्तारां दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भर्जनं भवबीजानामर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं। रामो राचमनिः सदा विजयते रामं रमेशं भजे। रामेणाभिहातनिशाचरचं रामाय तस्मै नमः। रामन्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं। रामे चित्तलयः सद्भवतु मे भो राम मामुद्धर। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानने ॐ नमैतिः। इति बुधकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।